ॐ नमो नारायणाय भगवते वासुदेवाय। श्री लक्ष्मी नृसिंह करावलंब स्तोत्रम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलंबम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीटकोटि संघट्टितांघ्रि कमलामल कान्तिकान्त लक्ष्मी लसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारदावदहनाकुल भीकरोरु ज्वालावलीभिरतिदग्धतनूरस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्धबडिशार्धजशोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारसर्पविषदग्धमहोग्रतीव्रदंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारवृक्षमखबीजमनन्तकर्म शाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलिनं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारसागरविशालकरालकाल नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लादखेदपरिहारपरावतार लक्ष्मी नृसिंह मम देहि करावलंबम्। संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रचुरार्धितस्य आर्तस्य मत्सरनिधाघसुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलंबम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञ मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलंबम्। एकेन चक्रमपरेण करेण शङ्खमन्येन सिन्धुतनयामलवं व्यतिष्ठन् वामेतरेण वरदाभयपद्मचिह्नं लक्ष्मी नृसिंह मम देहि करावलंबम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारनिवहे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलंबम्। प्रह्लाद नारद पराशर पुण्डरीका व्यासादि भागवत पुङ्गव हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलंबम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। संसारयोगसकलेप्सितनित्यकर्म सम्प्राप्य दुःखसकलेन्द्रियमृत्युनाश सङ्कल्पसिन्धुतनयाकुचकुङ्कुमाङ्का लक्ष्मी नृसिंह मम देहि करावलंबम्। आद्यन्त्यशून्यमजमव्ययमप्रमेयम् आदित्यरुद्रनिगमादिनुतप्रभावम् अम्भोदिजास्य मधुलोलुपमत्तभृङ्गा लक्ष्मी नृसिंह मम देहि करावलंबम्। वाराह राम नरसिंह रमादिकान्ता क्रीडाविलोलविधिशूलिसुरप्रवन्द्य हंसात्मकं परमहंसविहारलीलं लक्ष्मी नृसिंह मम देहि करावलंबम्। माता नृसिंहश्च पिता नृसिंहः भ्राता नृसिंहश्च सखा नृसिंहः विद्या नृसिंहो द्रविणं नृसिंहः लक्ष्मी नृसिंह मम देहि करावलंबम्। प्रह्लादमानससरोजविहारभृङ्गा गङ्गातरङ्गधवलाङ्गरमास्थिताङ्का। शृङ्गारसुन्दरकिरीटलसद्वराङ्गा लक्ष्मी नृसिंह मम देहि करावलम्बम्। श्रीशङ्करार्यरचितं सततं मनुष्यः स्तोत्रं पठेदिह तु सत्त्वगुणप्रसन्नं। सद्यो विमुक्तकलुषो मुनिवर्यगण्यो लक्ष्मीपदमुपैति स निर्मलात्मा। यन्माययोर्जितः वपुः प्रचुरप्रवाह मग्नार्थमत्र निवहोरुकरावलम्बम्। लक्ष्मी नृसिंहचरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। श्रीमन्नृसिंहविभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय। तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशापहाय हरये गुरवे नमस्ते। इति श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम्। ॐ नमो नारायणाय भगवते वासुदेवाय।